सप्तम्यां शुभतिथो वासरस्तु उत्तरा नक्षत्र युक्तायां शुभनक्षत्र शुभयोग एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथो श्री भगवतो आग्नेय श्रीमन् नारायण प्रीत्यर्थम् अस्मिन् शुभदिवसे मम कौंडिन्य गोत्रे उद्भवस्य बड़ा बेटा सम्यक् कुमारस्य मम द्वितीय कुमारस्य शिवार्थ कुमारस्य मम कुमारस्य उपनयन महोत्सव अंगभूतम् अस्मिन् स्थल शुद्ध्यर्थं शरीर शुद्ध्यर्थं शुद्धियाः वाचनम् आचार्य मुखेन कारयिष्ये। ध्रुवन्दे राजावनो ध्रुवन्देवो बृहस्पतिः ध्रुवन्तयन्द्रश्च राष्ट्रं धारयोदां ध्रुवं सुमूढमवस्तु सुप्रतिष्ठितमस्तु। तदङ्गत्वेन आदौ निर्विघ्नेन परिसमाप्त्यर्थं श्री महागणपते देवता आवाहनं करिष्ये। ओम प्रे टू गणेश भगवान। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः अनुष्ण्वन्नो दिव्यसेदसादनं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। महागणपति आवाहयामि ओम वहावं सुवहावं भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि नमयामि स्नानाङ्गचमनीयं समर्पयामि दिव्यपरिमलगन्धान् समर्पयामि वस्त्रार्थे उपवेशार्थम् आभरणार्थम् अक्षतान् समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमसिन्दूराभरणां समर्पयामि पुष्पाणि समर्पयामि पुष्पैः पूजयामि। ओम विनायकाय नमः विघ्नराजाय नमः गौरीपुत्राय नमः गणेश्वराय नमः स्कन्दाग्रजाय नमः अव्ययाय नमः पूताय नमः दक्षाय नमः द्विजप्रियाय नमः अग्निगर्भश्रे नमः इन्द्रश्रीप्रदाय नमः वाणीबलप्रदाय नमः सर्वसिद्धिप्रदायकाय नमः श्रीमहागणपतिदेवताभ्यो नमः। नानाविध परिमलवस्त्राणि समर्पयामि धूपमाग्रापयामि पुनश्चिद्भवो गन्धाढ्यो गन्धवत्तमः आग्नेय सर्वदेवानां धूपोऽयं प्रतिदृश्यते धूपमाग्रापयामि धूपमादर्शयामि यथा भागशः ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं दर्देन परिषञ्चामि अमृतोपस्तरणमसि स्वाहा प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा आवाहित वरुणान् आवाहित महागणपतिदेवताभ्यो नमः। फलं निवेदयामि उभयवरदाम्बूलं समर्पयामि हिरण्यगर्भाय नमः दक्षिणान् समर्पयामि सर्वोपचारपूजां समर्पयामि उत्तरनीराजनं करिष्ये। ओम नमो व्राताये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीमदवर्तये नमो नमः। आवाहित महागणपते देवताभ्यो नमः कर्पूरमङ्गलनीराजनं दर्शयामि नीराजनानन्दरे आचमनीयं समर्पयामि आचमनीयानन्दरे परिमलपत्रपुष्पाणि समर्पयामि रक्षान् धारयामि नमस्करोमि।
राजाधिराजाय प्रजज्ञसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः आवाहिता महागणपते देवताभ्यो नमः वेदोक्तमन्त्रपुष्पाणि समर्पयामि प्रार्थनं करिष्ये वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव मम सर्व कार्येषु सर्वदा आवाहिता महागणपति देवता प्रीत्यर्थं मनसा उद्दिष्ट प्रार्थनानु समर्पयामि आवाहिता महागणपते देवताभ्यो नमः सुप्रीता सुप्रसन्ना भवन्तु सजमानस्य सजमान्यायः सुकुमारस्य सकलविघ्नपरिहारोऽस्तु महागणपति देवता प्रसादपदसिद्धिरस्तु आवाहिता महागणपतये नमः यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च अनङ्गत्वेन कलशाराधनं करिष्ये ॐ कलशं गन्धाक्षता पत्रपुष्पैरभ्यच्छ तस्योपरि हस्तं निधाय ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रासमाश्रिताः मूले दत्रस्थो ब्रह्मा मध्ये मातृगणाश्रिताः कुक्षरावसागरा सर्वे सप्तद्वीपावन्दरः ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः Where did you get that shirt from? सर्वे कलशासमाश्रिताः आयासते पूजातनं दुर्दक्षिणकारिकाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु आत्मनः पुरतः शोधिते दानवेदं प्रयत्स्या तदमये सौवर्णं ताम्रं वाकरकं सुगन्धोदितबोरजं रत्नहारककुण्डलवसंयुतं चन्दनानि नारिकेलं शिरस्कं विन्यस्य अस्मिन् कलशे कुम्भोः वर्णान्धरोपे पुनरेकाक्षमावाहयामि ॐ हिमं मे वर्णश्वदेहवद्यासमृणय त्वाममस्तु राजके तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशा आस्ते धुमानोभिर्भिः अहेनमानो वृणेह बोदृशं समान आय प्रमोषेः अस्मिन् कलशे कुम्भोः भुवः पुंसवः भूर्भवस्वः अन्तरुपे फलैकाक्षावाहयामि पुराय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः आद्यं पादं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीं समर्पयामि स्नापयामि स्नानाङ्गहाक्षणीयं समर्पयामि आवाहिता पूर्णान्धरोपे पुण्डरीकाक्षाय नमः वस्त्रं समर्पयामि यवं वस्त्राणि विमसावसाने युवोरच्छन्द्रमन्तवो हसर्गाः आवाहितवरदानि विश्व तथेन मित्रावरणा सुचेते आवाहिता वर्णान्तरोपे पुण्डरीकाक्षाय नमः वस्त्रयुग्मं समर्पयामि उपवीतार्थम् आभरणार्थम् अलङ्करणार्थम् अक्षदानं समर्पयामि दिव्यपरिमलगन्धान् समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमसिन्दूराभरणं समर्पयामि पुष्पाणि समर्पयामि ॐ केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः अवाहिता वर्णान्तरोपे पुण्डरीकाक्षाय नमः नानाविधानि समर्पयामि धूपमाग्रापयामि अनन्तगन्धवो दिव्यो गन्धाढ्यो गन्धवोत्तमः आग्रेव सर्वदेवानां भोजं प्रतिष्ठता यथा भागशः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य देवकी धियो यो नः प्रचोदयात् अवाहिता वर्णान्तरोपे पुण्डरीकाक्षाय नमः अमृतफलं निवेदयामि भूमेवलदाम्भोलं समर्पयामि हिरण्यगर्भाय नमः तीर्थदक्षिणान् समर्पयामि सर्वोपचारपूजां समर्पयामि उत्तरनीराजनं करिष्ये उद्देश्यस्वजातवेदो वन्दं निर्धनमः अशोकश्रमञ्चमावह देवनञ्च आवाहिता वर्णान्तरोपे पुण्डरीकाक्षाय नमः कर्पूरमङ्गलनीराजनं दर्शयामि कक्षान् धारयामि नमस्करोमि ॐ
भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतकर्मणा भगवतकर्म करिष्यामि भगवान् वासुदेव प्रणीतो भगवान् संकर्षण प्रणीतो भगवान् प्रद्युम्न प्रणीतो भगवान् निरञ्जन प्रणीतो ओम तत्सदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम नमश्चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नः सुदर्शनः प्रचोदयात् एषा आत्मा सर्वज्ञः सर्वदेशे सर्वेश्वरः एषा गुरेशा भगवान् वासुदेवः एषा गुरेशा भगवान् संकर्षणः एषा गुरेशा भगवान् प्रद्युम्नः एषा गुरेशा भगवान् अनिरुद्धः इत्युक्त्वा रक्तक्षो शान्तिपवित्रमन्त्रान् वाचयेत् अथ शुद्धिमन्त्राः ॐ ददिक्रामिं भवकार्यं जिष्णोरश्यस्य पुराविनामुखायरदं नमनाय वंशितारधिने आपोषशामयो भवस्तानवोर्जेदलादन महेरणाय क्षसे योगशिवनमोषः तस्य वाजयते हनः श्रुतिर्मातरः तस्मादङ्गमावो यस्य क्षयायुष्मरः आपोषणयताचरः हिरण्यवर्णाशयपावकाः याशुगातकश्यपो याशुन्दः अग्नेया गर्भं दिदरे विरोपास्तानाशुष्टस्यो नाभवन्तो या सागं राजावरणयाति मध्ये सत्यान्नदया पश्यञ्जनानां मदश्रुषयो या पावकास्तार आवशङ्कस्यो नाभवन्तो या सा आं देवाधिपकरणन्ते मक्षय्यान्तरिक्षे बहुधा भवन्ते या पदवे पयसोदन्ते शुक्रास्तार आवशङ्कस्यो नाभवन्तो शिवे नमः चक्षुषावश्यदावश्यवया तनवोपस्पृशदत्वशं मे सर्वागम् अग्नेघं रक्षुषदो भवे भवैवच्छोपनमोजो निदत्ता ओमानस्वर्जनः पवित्रेण विचक्षणीः यः पोदासमागमा पुनन्धुमादेव जनाः पुनन्धुमनवोदिया पुनन्दविश्वायः जातवेद पवित्रेण मदाहिव शुक्रेण देवदिज्यते अग्ने कृत्वा कृतोमृतम् यत्ते पवित्रमर्चसे अग्ने विनदमन्धर ब्रह्मदेन मनीमहे उभाभ्यां देवसविदः पवित्रेण समेन च इदं ब्रह्म मनीमहे वैश्वदेवे देव्यागाद यस्ये भक्वेस्तनवो विदपृष्टाः तया मदन्दस्सुतमाध्येषु वैगस्यामावदयोर्येण वैश्वानरो रश्मिभिर्मामनादो पादप्राणेने शिरोमयो भूः या वा प्रथमे पयसा वयोभिः प्रदावरे यज्ञे मावनीता बृहद्भिः समदस्तुभिः परिशिष्टैर्देववन्मभिः अग्निरक्षैः पुनाहिव येन देवावनधा येनापो दिव्यङ्गशः येन ब्रह्मेण ब्रह्मणा इदं ब्रह्ममनीमहे यः पवमानेरद्येति यशुभिः समृतमृतम् सर्वगं सपोदमाश्नाति स्वरिगं मादरिश्वः पवमानेर्योऽद्येति यशुभिः समृतमृतम् तस्मै सरस्वतीर्महे क्षीरकं सत्पिर्मदोदकं पवमाने स्वस्तयनीः सुदगाये पयस्वरीः यशुभिः समृतमृतः इमं लोकमदोमं कामान् समर्दयन्तनः देवेर्देवे समामृताः पवमाने स्वस्तयनीः सुदगाये कृतस्वदः यशुभिः समृतोरुषः ब्राह्मणेश्वरगम्भिदम् येन देवा पवित्रेण आत्मानं वरदे सदा तेन सहस्रधारेण पवमान्यं पुनन्धुमा राजावत्यं पवित्रं शतोऽध्यामगं हिरण्मयं तेन ब्रह्मविदोमयं भूतं ब्रह्ममनीमहे इन्द्रस्वनीते सहवामनादो सोमस्वस्यावरणस्य मीच्छा यमो राजा प्रमनाभिपुनादमा जातवेदा मूर्जयन्तामुनादो ॐ भूर्भुवः स्वः ॐ तच्चयो रावणीमहे गाधं यज्ञाय गाधं यज्ञवदये दैवे स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वञ्जिगाधवेशजं शन्नोऽस्तद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि प्रदं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्भक्तारमवदो अवधो माम् अवधो भक्तारम् ॐ शान्तिः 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 ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं
प्रथमवादिशं सत्यमवादिशं तन्मामावेद तद्भक्तारमावेद आवेन्माम् आवेद्भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं प्रथमवादिशं सत्यमवादिशं तन्मामावेद तद्भक्तारमावेद आवेन्माम् आवेद्भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ पुण्याहं भवन्तो ब्रवन्तो ॐ पुण्याहं भवन्तो ब्रवन्तो पुण्याहं भवन्तो ब्रवन्तो ॐ स्वस्तिं भवन्तं ब्रवन्तो ॐ स्वस्तिं भवन्तं ब्रवन्तो ॐ स्वस्तिं भवन्तं ब्रवन्तो ॐ स्वस्तिः ॐ वृद्धिं भवन्तं ब्रवन्तां कर्म समृद्धिः ॐ वृद्ध्यतां समृद्धिरस्तु ॐ वृद्ध्यतां कर्म समृद्धिरस्तु आवाहित वर्णान्तरोऽपि पुनरीकाक्षाय नमः यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनः आगमनाय च कलश hold the कलश ॐ शान्तिः अस्तु पुष्टिः अस्तु तुष्टिः अस्तु अविघ्नमस्तु आरोग्यमस्तु ऐश्वर्यमस्तु शिवं कर्मास्तु अस्मिन् कूर्चे किञ्चिन्निनीय तेन कलशस्तपवित्रोदकेन ॐ प्राच्यां दिशि वासुदेवो मार्जयन्तं प्राच्यां दिशि वासुदेवो मार्जयन्तं दक्षिणां दिशि सङ्कर्षणो मार्जयन्तां प्रदिच्छां दिशि प्रद्युम्नो मार्जयन्ताम् उदिच्छां दिशि अनिरुद्धो मार्जयन्ताम् ऊर्ध्वायां महापुरुषो मार्जयन्ताम् अधरायां श्रीमन्नारायणो मार्जयन्ताम् अधरायां श्रीमन्नारायणो मार्जयन्ताम् एवं गुणेशण विशिष्टायां श्री भगवतो आग्नेय श्रीमन् नारायण प्रीत्यर्थं तेभ्यः ब्राह्मणेभ्यः नाना गोत्रेभ्यः नानेभ्यः स्वस्ति पुण्याः वाचन जप दक्षिण तेभ्यः संप्रदते नमः पानी देना स्पून में थोड़ा पानी हाथ में बस स्वस्ति पुण्याः वाचना समृद्धिरस्तु शतमानं भवति शताय पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति तथा पुण्याः जलं प्रोक्ष्य ॐ देवः सत्त्वा सविदप्रसवे अश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम् अश्विनोर्वेषच्छ्रेण तेजसे ब्रह्मवत्ससाय गच्छामि अपवित्रा पवित्रो वा सर्वावस्थाङ्गलो विव यस्मने पुनरेकाक्षं सर्वाभ्यन्तरश्रुतिः स्वस्ति पुण्याः वाचन समृद्धिरस्तु पूर्वे उच्चरित एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथो श्री
भगवतु आग्नेय श्रीमन् नारायण प्रीत्यर्थं गोत्रस्य बड़ा बेटा का नाम शिवा मम कुमारस्य उपनयन महोत्सव अंगभूतं रक्षाबंधन धारणांग रक्षाबंधन This is going to be part 2.